ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजल शयनं पद्मनाभम् सुरेशम् विश्वाधारं गगनसदृशं मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमल नयनं योगि धृध्यानगम्यम् वन्दे विष्णुं भव भयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीतकंशेयवा साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकाय दाक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेक रूपाय रूपा विष्णवे प्रभ विष्णवे सशङ्कचक्रं सकिरीट कुण्डलं सपीत वस्त्रम् सरसि सहार कौस्तु विष्णुम् शिरसा चतुर्भुजम् छायायाम्